श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं एकोनविंशाधिक शततमः सर्गः। एतत् श्रुत्वा शुभं वाक्यं राघवेणानुभाषितं ततः शुभतरं वाक्यं व्याजहार महेश्वरः। पुष्कराक्ष महाबाहो महावक्ष परन्तप दिष्ट्या कृतमिदं कर्मं त्वया धर्मभृतांवर। दिष्ट्या सर्वस्य लोकस्य प्रवृद्धं दारुणं रतम अपवृत्तं त्वया सख्ये रामरावणजं भयम्। आश्वास्य भरतं दीनं कौसल्यां च यशस्विनीं कैकेयीं च सुमित्रां च दृष्ट्वा लक्ष्मणमातरम्। प्राप्य राज्यमयोध्यां च नन्दयित्वा सुहृज्जनम् इक्ष्वाकूनां कुले वंशं स्थापयित्वा महाबल। इष्ट्वा तुरगमेदेन प्राप्य चानुत्तमं यशः ब्राह्मणेभ्यो धनं दत्त्वा त्रिदिवं गन्तुमर्हसि। एष राजा दशरथो विमानस्थः पिता तव काकुत्स्थमानुषे लोके गुरुस्तव महायशाः। इन्द्रलोकं गतः श्रीमान् स्वया पुत्रेण तारितः लक्ष्मणेन सह भ्रात्रा त्वमेनमभिवादय। महादेव वच श्रुत्वा राघवसह लक्ष्मणः विमानशिखरस्थस्य प्रणाममकरोत् पितुः। दीप्यमानं स्वया लक्ष्म्या विरजोम्बरधारिणां लक्ष्मणेन सह भ्रात्रा ददर्श पितरं प्रभुः। हर्षेण महताविष्टो विमानस्थो महीपतिः प्राणैः प्रियतरं दृष्ट्वा पुत्रं दशरथस्तताम् आरोप्याङ्गे महाबाहुर्वरासनगतः प्रभुः। बाहुभ्यां सम्परिष्वज्य ततो वाक्यं समाददे न मे स्वर्गो बहुगतः समानश्च सुरर्षभैः। त्वया राम विहीनस्य सत्यं प्रतिशृणोमि ते अद्य त्वां निहता मित्रं दृष्ट्वा सम्पूर्णमानसं। निवतीर्ण वनवासं च प्रीतिरासीत् परा मम। कैकेय्यानि चोक्तानि वाक्यानि वदतां वर तव प्रव्राजनार्थानि स्थितानि हृदये मम। त्वां तु दृष्ट्वा कुशलिनं परिष्वज्य स लक्ष्मणम् अद्य दुःख विमुक्तोऽस्मि स्नेहारादिव भास्करः। तारितोऽहं त्वया पुत्र सुपुत्रेण महात्मना अष्टावक्रेण धर्मात्मा कहोलो ब्राह्मणो यथा। इदानीं च विजानामि यथा सौम्य सुरेश्वरैः वदार्थं रावणस्येह पिहितं पुरुषोत्तमं। सिद्धार्था खलु कौसल्या सा त्वां रामगृहं गतं। वनान्निवृत्तं संहृष्टा द्रक्ष्यते शत्रुसूदनं। सिद्धार्थः खलु ते राम नराये त्वां पुरीं गतं। राज्ये चैवाभिषिक्तं च द्रक्ष्यन्ते वसुधातिपम्। अनुरक्तेन बलिना शुचिना धर्मचारिणा इच्छेयं त्वामहं द्रष्टुं भरतेन समागतं। चतुर्दश समा सौम्य वने निर्यातितास्त्वया वसता सीतया सार्धं प्रस्थिप्य मत्प्रीत्या लक्ष्मणेन च। निवृत्तवनवासोऽसि प्रतिज्ञा पूरिता त्वया रावणं चरणे हत्वा देवताः परितोपिताः। कृतं कर्म यशः श्लाघ्यं प्राप्तं ते शत्रुसूदन। भ्रातृभिः सह राज्यस्थो दीर्घमायुरवाप्नुहि इति ब्रुवाणं राजानं रामः प्राञ्जलिरम् अब्रवीत्। कुरु प्रसादं धर्मज्ञ कैकेय्या भरतस्य च सपुत्रां त्वां त्यजामीति यदुक्ता कैकेयी त्वया। न शापकैकेयीं घोरः सपुत्रां न स्पृशेत् प्रभो।
ततेति समाराज्ञां राममुक्त्वा कृताञ्जलिं लक्ष्मणं च परिष्वज्य पुनर्वाक्यमुवाचः रामं शुश्रूपता भक्त्या वैदेह्या सह सीतया कृता मम महाप्रीतिः प्राप्तं धर्मफलं च ते धर्मं प्राप्स्यसि धर्मज्ञ यशश्च विपुलं भुवि रामे प्रसन्ने स्वर्गं च महिमानं ततोत्तमम् रामं शुश्रूष भद्रं ते सुमित्रानन्दवर्धन रामः सर्वस्य लोकस्य हितेष्वभिरतः सदा एते सोन्द्रास्त्रयो एते सेन्द्रास्तयो लोका सिद्धाश्च परमर्षय अभिवाद्यमात्मानम् अर्चन्ति पुरुषोत्तमम् एतदुक्तमव्यक्तम् अक्षरम् ब्रह्म सम्मितम् देवानां हृदयं सौम्य गुह्यं रामः परन्तपः अवाप्तधर्माचरणं यशश्च विपुलं त्वया एनं शुश्रूपता व्यग्रं वैदेह्या सह सीतया इत्युक्त्वा लक्ष्मणं राजा स्नुषां बद्धाञ्जलिं स्थिताम् पुत्रीत्याभाष्य मधुरं शनैरेणामुवाचः कर्तव्यो न तु वैदेही मन्युस्त्यागमिमं प्रति रामेणेदं विशुद्ध्यर्थं कृतं वै त्वद्विदैपिना सुदुष्करमिदं पुत्री तव चारित्रलक्षणं कृतं यत्तेऽन्यनारीणां यशो ह्यभिभविष्यति न त्वं कामं समाधेय भर्तृशुश्रूषणं प्रति अवश्यं तु मया वाच्यम् एष ते दैवतं परम् इति प्रतिसमादिश्य पुत्रो सीतां च राघवः इन्द्रलोकं विमानेन ययो ययौ दशरथो नृप विमानमास्ताय मानुभावः श्रिया च संहृष्टतनुर्नृप नृपोत्तम आमन्त्र्य पुत्रौ सह सीतया च जगाम देवप्रवरस्य लोकम् इत्याश्रये श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे एकोनविंशत्यधिकशततमः सर्गः।